गणेशपुराणं क्रीडाखण्ड सप्ततितमोऽध्यायः। देवान्तकस्य वधः पुरप्रवेशनञ्च। क उवाच एवं वदति यावत्स भयभ्रान्तसुरान्तकः तावद्देवो दधारैनम् उत्सङ्गे लघुबालवत् कृत्वा पद्मासनं चारो गणेशस्वप्रभावतः उवाच चैनं दैत्येन्द्रं वरं स्मर निजं शुभम् स दैत्यो रदनं चास्य धृत्वा हस्तद्वयेनः दोलयामास देहं स्वम् अन्तरिक्षे मुहुर्मुहुः यावत् पपात भूपृष्ठे भुङ्क्त्वा दन्तं सुरान्तकः तावद्दधार तं देवः स्वदन्तं लाघवाद्विभुः आहनत्तेन दन्तेन मस्तके तं सुरान्तकम् जगर्ज च महारावैर्गर्जयन् विदिशो दिशः चालयन् पृथिवीं सर्वां पातालान् यखिलानि च द्विजाघातेन शतधा देहोऽस्य तत्क्षणात् अस्रुवृष्टे पपताशो गगनान् मेघवृष्टिवत् उत्पातं मेनिरे लोकाः सर्वे भूतलवासिनः दैत्यदेह गतं ज्योतिस्तं विवेश विनायकम् पश्यतां सर्वदेवानां प्रधनालोकितं पुनः देहस्तु निपपातस्य धरापृष्ठे त्रियोजनम् चूर्णयन् वृक्षसङ्घातान् पर्वतान् पादपैर्युतान् एवं दृष्ट्वा गतिं तस्य सैनिकाश्च दिशो दश याताश्च कतिचिन्नाशं प्राप्तास्तद्देहपाततः मुमुचु पुष्पवर्षं ते देवा स्वस्थानमागताः देवदुन्दुभयोनिदुर्नृपदुन्दुभिः निःस्वनैः दिशश्च विमला आसन् ववुर्वाता सुखावः तेजांसि वह्निर्लोकानां प्रसन्नानि तदाभवन् प्रतिकूलवहानद्य आसन् सन्मार्गगास्तथा ततः शक्रादयो देवा मुनयस्तं पुपूजिरे तुष्टुवो परया भक्त्या देवदेवं विनायकम् विमोचित वयं बन्धात् देवान्तककृताद्विभो उपेन्द्र इव देवेन्द्र कार्यं यस्मात् कृतं त्वया उपेन्द्र इति नाम्ना त्वं ख्यातिलोके गमिष्यसि वयं स्वस्वाधिकारेषु निरातङ्का वसामहे स्वाहा स्वधावषट्कारा भविष्यन्ति गृहे गृहे एवमुक्त्वा
कृत्वा नमस्कृत्य देवं ते च प्रदक्षिणम् अनुज्ञातययुः सर्वं स्वं स्वं स्थानं मोदान्विताः मुनयश्च तदा देवैर्हृषिकेशेति नाम च कृत्वा नत्वा ययुः स्वं स्वमाश्रमं हर्षनिर्भराः ततः सर्वे धराधीशाः सम्पूज्य च प्रणम्य च ऊचुर्विनायकं देवम् उद्धृता धरणी त्वया दैत्यभाराक्रान्ता तस्मात् त्वं धरणीधरः इत्युक्त्वा ते गता स्वस्वपत्तनानि तदाज्ञया ततः पश्चात् पश्यति स्म काशीराजो विनायकं सिंहारूढं बालरूपं क्रीडन्तं बालकैः सह बालोऽपि तं नृपं दृष्ट्वा लिलिङ्गपरमादरात् उभावानन्दभरितो मुञ्चतो श्रोणिनेत्रतः तत ऊचे नृपो देवं महद्भाग्यं ममोदितं ब्रह्मादीनामगम्यं यत् परं ब्रह्म सनातनम् तन्मे धृग्गोचरं नित्यं पूर्वपुण्यफलोदयात् विश्वस्य कारणानां च कारणं तद्विवर्जितम् वेदान्तवेद्यं सज्जोतिर्ज्योतिषामपि भास्वरम् नानारूपमरूपं यद्बालरूपेण मे गृहे क्रीडते स्वेच्छया पृथ्वी भरहारी मनोहरम् क्रीडते स्वेच्छया पृथ्वी भरहारी मनोहरम् कवच एवं श्रुत्वा स्तुतिं तस्य प्रम्रोज्याश्रोणे विघ्नराट् उवाच न क्षणं त्वत्तो यामि दूरं कदाचन ततो राजा पुपूजैनम् उपचारैरनेकशः ततो वादित्रनिर्घोषैर्बन्दिशब्दैर्विमिश्रितैः सुरान्तकवधाद्धर्षयुक्तैः सेनाचरैः सह विनायकं बालरूपं स्तुवद्भिः स्वपुरं ययो विसृज्य सर्वलोकांश्च दत्त्वा वासांसि चैकशः ताम्बूलानि च केषाञ्चित् पुरस्कृत्य विनायकं विवेश स्वगृहं रम्यं हर्षनिर्भरमानसः विवेश स्वगृहं रम्यं हर्षनिर्भरमानसः इति श्रीगणेशपुराणे क्रीडाखण्डे बालचरिते पुरप्रवेशो नाम 70तमोऽध्यायः।